हेलो दोस्त, नमस्कार। क्या आपको शेर और खरगोश की कहानी पता है? क्या आप ये कहानी मुझे आप संस्कृत में सुना सकते हैं? ठीक है, मैं आपको यह कहानी संस्कृत में सुनाता हूँ। आप कहानी के बाद मुझे यह बताना कि इस कहानी से हमें क्या शिक्षा मिलती है। कस्मिंश्चित अरण्ये भासुरकः नाम सिंहः वसति स्म, सः अतीव शक्तिशाली। भासुरकः विना कारण मारयति स्म, अतेन वंश्य अन्य मृगा कष्टम अनुभवन्ति स्म, अतः एकदा ते मृगा सम्भूय गत्वा भासुरकं प्रार्थितवन्तः स्वामिन् विना कारणम् एवं मृगाणां मारणेन भवतः कः लाभः, एकस्य एव मृगस्य खादनेन भवतः उदपूर्ण भवति किल, अतः अद्य आरभ्य भवतः आहारार्थ प्रतिदिनम् एकं मृग वयमेव प्रेषयिष्यामः, भवान् तं मृग खातु न पीड्यतु इति। तदा भासुरकः उक्तवान् तथैवस्तु, परन्तु यस्मिन् दिने मम समीप मृगः न आगमिष्यति तस्मिन् दिने सर्वान् अपि मृगान् मारयिष्यामि एव इति। मृगाः तत् अङ्गीकृतवन्तः, ततः आरभ्य प्रतिदिनम्।